अष्टाध्याय्याम् अनुवृत्तिः इति एका महती वैज्ञानिकप्रक्रिया अस्ति। यथा वयम् आधुनिकसङ्गणकभाषायां पूर्वतनं भ्यारियेबल् पुनः उपयुज्मः, तथैव भगवान् पाणिनिः अल्पाक्षरैः महार्थं प्रतिपादयितुं शब्दस्य पुनः पुनः आवृत्तिं न करोति, अपि तु अनुवृत्तिं करोति। अस्याः अनुवृत्तेः त्रयः मुख्याः प्रकाराः सन्ति। गङ्गाप्रवाहवत्। यथा गङ्गानदी निरन्तरं प्रवहति, मध्ये क्वचिदपि न विरमति, तथैव एषा अनुवृत्तिः क्रमेण एकस्मात् सूत्रात् द्वितीयं प्रति गच्छति। शब्दः विना कञ्चन विघ्नं प्रतिसूत्रं गच्छति। उदाहरणम् अष्टाध्याय्याः तृतीय अध्याये प्रथमपादे प्रत्ययः तथा च परश्च इति अधिकारद्वयम् अस्ति। एतयोः अनुवृत्तिः पञ्चम अध्यायस्य अन्तं यावत् गङ्गाप्रवाहवत् निरन्तरं चलति। सिंहविलोकनम्। यथा कश्चन सिंहः मार्गे गच्छन् मध्ये मध्ये पृष्ठतः पश्यति यत् कोऽपि आगच्छति वा इति, तथैव एषा अनुवृत्तिः भविष्यति। लक्षणम् अग्रिमसूत्रे वर्तमानः कश्चन शब्दः स्वस्य सिद्धिं कर्तुं पूर्वतनसूत्राणां सहायतां गृह्णाति। उदाहरणम् आर्धधातुकषड्बलादेः। उदाहरणम् आर्धधातुकषड्बलादेः। यदा वयं पुगन्तलघुपदस्य च इति सूत्रेण गुणं कुर्मः, तदा ईडगमस्य स्थितिं ज्ञातुं वयं पुनः पृष्ठतः आर्धधातुकषड्बलादेः इति सूत्रस्य बलादि आर्धधातुक इति नियमं पश्यामः। मण्डूकप्लुतिः। यथा एकः मण्डूकः एकस्मात् स्थानात् अन्यत्र उत्प्लवति, मध्ये कानिचन स्थानानि त्यजति, तथैव एषा अनुवृत्तिः भवति। लक्षणम् कश्चन शब्दः एकाधिकानि सूत्राणि विहाय साक्षात् परवर्तिनि सूत्रे गच्छति। उदाहरणं विभाषा इति पदम्। उदाहरणम् अष्टाध्याय्यां विभाषा इति शब्दः अनेकवारं मण्डूकप्लुत्या गच्छति। यथा न वेति विभाषा इति संज्ञासूत्रस्य अधिकारः सर्वत्र न भवति, अपि तु यत्र आवश्यकता वर्तते तत्रैव मध्ये कानिचन सूत्राणि विहाय उत्प्लवति।